वाल्मीकीय रामायणं बालकाण्डं अथ एकोनविंशः सर्गः। तच्छ्रुत्वा राजसिंहस्य वाक्यमद्भुतविस्तरं हृष्टरोमा महातेजा विश्वामित्रोऽभ्यभासत सदृशं राजसार्दूल तवैव भुवि नान्यतः। महावंश प्रसूतस्य वसिष्ठभ्य प्रदेशिनः यत्तु मे हृदगतं वाक्यं तस्य कार्यस्य निश्चयं कुरुष्व राजसार्दूल भव सत्यप्रतिश्रवः। अहं नियममातिष्ठे सिद्ध्यर्थं पुरुषर्षभ तस्य विघ्नकरौ तु राक्षसौ कामरूपिणौ व्रते तु बहु सशश्चीर्णे समाप्त्यां राक्षसविमौ। मारीचश्च सुबाहुश्च वीर्यवन्तौ सुशिक्षितौ तौमांसरुधिरोघेण वेदीं तामभ्यवर्षताम् अवधूते तथा भूते तस्मिन् नियमनिश्चये कृतश्रमो निरुत्साहस्तस्माद्देशादपाक्रमे न च मे क्रोधमृत्सष्टुं बुद्धिर्भवति पार्थिव। तथा भूता हि साचर्या नासापस्तत्र मुच्यते स्वपुत्रं राजसार्दूल रामं सत्यपराक्रमं काकपक्षधरं वीरं ज्येष्ठं मे दातुमर्हसि। सक्तो घोष मया गुप्तो दिव्येन स्वेन तेजसा राक्षसा ये विकर्तारस् तेषामपि विनाशने श्रेयश्चास्मै प्रदास्यामि बहुरूपं न संशयः। त्रयाणामपि लोकाणां येन ख्यातिं गमिष्यति न च तौ राममासाद्य शक्तो स्थातुं कथञ्चन न च तौ राघवादन्यो हन्तुमुत्सहते पुमान्। वीर्योत्सिक्तो हि तौ पापौ कालापाशवशं गतौ रामस्य राजसार्दूल न पर्याप्तौ महात्मनः न च पुत्रगतं स्नेहं कर्तुमर्हसि पार्थिव। अहं ते प्रति जानामि हतौ तौ विद्धि राक्षसौ। अहं वेद्मि महात्मानं रामं सत्यपराक्रमं वसिष्ठोऽपि महातेजा ये चे मे तपसि स्थितः यदि ते धर्मलाभं तु यशश्च परमं भुवि। स्थिरमिच्छसि राजेन्द्र रामं मे दातुमर्हसि यद्यभ्यनुज्ञं काकुत्स्थो ददते तव मन्त्रिणः। वसिष्ठ प्रमुखः सर्वे ततो रामं विसर्जय अभिप्रेतमसंसक्त मात्मजं दातुमर्हसि। दशरात्रं हि यज्ञस्य रामं राजीवलोचनं नात्येति कालो यज्ञस्य यथायं मम राघव तथा कुरुष्व भद्रं ते मा च शोके मनः कृतः। इत्येव मुक्ता धर्मात्मा धर्मार्थसहितं वचः विररामा महातेजा विश्वामित्रो महामतिः। स तन्निशम्य राजेन्द्रो विश्वामित्र वचः शुभं शोकेन महताविष्टश्चचाल च मुमौम च। लब्धसंजस्तदुत्थाय व्यसीदत भयान्वितः इति हृदयमनो विदारणं मुनिवचनं तदतीव शुश्रुवान् नरपतिरभवन् महान् महात्मा व्यथितमनः प्रचचालचासनात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकोनविंशः सर्गः।